ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरदसर्वजनं मे वशमो वशमानय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवज्यैकरूपिण्यै नमौ नमः शिवाय ॐ ॐ श्रीगुरुभ्यो नमः ॐ गं गं गणपतये नमः श्रीरत्नगर्भगणेशविलासस्तुतिः स्वामदेवतनुभवं निज वामभागसमाश्रितं वल्लभामाग्लिश्य तन्मुखवल्गुवेक्षणदीक्षितम् वातनं सुखदायिनं वारणाननमाश्रये वन्दारुवे कारणं जगतां कलाधरधारिणं शुभकारिणं कायकान्तिजितारुणं कृतभक्तपापविधारिणम् वाद सहारिण वाराणसी संचारिण वाराण वंदारुवेघ्न निवारण सागर तारक मायावी माया विगुहनावारक मृत्युभयपरिहारकुभदोष निवारकों

वारणाननमाश्रये वन्दारुवेघ्ननिवारणं तुङ्गमूषकवाघनं सुरपुङ्गवारिविमोहनं मङ्गलायतनं महाजनभृङ्गशाण्डिविधायिनम् अङ्गजन्तकरन्दनं सुखभृङ्गपद्मोद्वञ्चनं वारणानमाश्रये वन्दारुवेघ्ननिवारणम् राघवेश्वरक्षकं रक्षौघशिक्षणदक्षकं श्रीश्रीघलं श्रितमौनिवचनामोघता सम्पादनं शागनीयदयागुणं भगवत्तपःफलपूरणं कुवारणाननमाश्रये वन्दारुविघ्ननिवारणम् कञ्चनश्चुतिगोप्यभावमचिञ्चनांश्च दया

ुभं तत्सुभं युकराम्बुज तव सिक्दिक्प्रतिश्रियमग्निवारणानमाश्रये वन्दृदिग्ननिवारणं राजराजकिरीटकोटिविराजमान मणिप्रभुञ्जरञ्जितमञ्जुराङ्ग्रिसरोजमज मृजिनापहम् भञ्जकं दिविषद्विषा मनुरञ्जकं मुनि सन्तते भर्गणं सुरदुष्टनिजपद विस्तरं तुष्टशिक्षण दुर्भं मुनि पुष्टितुष्टिष्टप्रदम् अष्टमूर्तिसुतं सुकरुणाविष्टमविनष्टादरम्

वारणाननमाश्रये वन्दारुविघ्ननिवारणं पुण्डरेककृतानाशिखण्डकलितशिखण्डकं पुण्डलीश्वरमण्डितोदरमण्डयेशाभीष्टदं दण्डपाणिभयापकं मुनिमण्डलीपरिमण्डलं वारणाननमाश्रये वन्दारुविघ्ननिवारणम् याशीढमर्जिमनोहदयेश्रिष्टमाश्रिष्टं गिरीश गिरीशजाभ्यां सादरं श्रौढसरसकवित्वसीद्धि मूढनिजभक्तावनं वारणाननमाश्रये वन्दारुविघ्ननिवारणं पाणिधृत पापाणि द्रुतपाशाङ्कुशं गीवाणगणसन्दर्शकं सो नदीदितिमप्रमेयमपर्णया परिपोषितम् आणखं च कुनीष्ठदं विश्राणि तद्विजनामितं वारणानमाश्रये वन्दारुविघ्ननिवारणम् भूतभव्य

वारणाननमाश्रये वन्दारुविघ्ननिवारणं सानुकम्पमनारतं मुनिमानसाव्यमरालकं दीनदैन्यविनाशकम् सितभानुरेखाशेखरं गानरसदि गीतसुचरितवेदपमोदकं वारणाननमाश्रये वन्दारुविघ्ननिवारणम्

तत्पलाय गणेशमर्चतो निष्फलं न तदर्पणं यः फले भूत श्रुतोनां तत्फलानामीश्वरम् वरणाननमात्र अम्बरं यद्वद्धि निर्मलमं यद्वद्विनिर्मलमम्बुधैराच्छाद्यते बिम्बभूतममुष्य जगतः सम्ब म्बहिः सङ्गोहितं धेरम्बमालम्बं स्वतां मारणाननमात्रये वन्दुविघ्ननिवारणं दम्ब दम्भकर्माचरणकृतसौरम्बयाजिमुखे मनुस्तम्भकारिणमङ्गनाकुच वातुरै। शम्भुसुतमाराधितं कृतिसम्भवाय च कामिभिर्वारणानमात्र एवं दारुविघ्ननिवारणं सौविभूतगणेश्वरं तप्रेमत्मस्तुतिपरे कामितप्रदमर्दिने द्रुतसोमोमभयदय अभयदमाश्विने श्रीमता नवरात्रदीक्षोद्धाव वैभवभावितम् ವಾರಣನ ಮಾತ್ರ ದಾರು ವಿಘ್ನ ನಿವಾರಣ ಆಯುರಾರೋಗ್ಯಾಧಿಂ ಪ್ರತಿಯಂ ಹೇಯಸೆ ಸರ್ವಾದೂಯಸೆ ಸಂಭಿ ಜೀವ ವಿಯೋ ಕಾಲಪಾಯ ವಾರಣ ಏಾರು ವಿಘ್ನ ನಿವಾರಣ ವೈರಿಷಕ್ತ ನಿರಸಕ ಕಾಮಿ ಕಾತಜೀವಿ चौरिचिन्ताहारकं मृतनारिकेलाहारकं दूरनिर्जितपातकं संसारसागरसेतुकं वारणाननमाश्रये कालकाल कालकालभवं कलिकालकाघविरोधिनं मूलभूतमुममुष्य जगत श्रीलतोपज्ञायितं कीलकं मन्त्रादिसिद्धे पालकं वारणानन मात्रये वं दारुविघ्ननिवारणम् भावुकारं भावसरसं भावितं भर्गेप्सितं सेवतावनदीक्षितं सह भावमोजस्तेजसोः पावनं देवेषु सामस्तावकेष्व विधायकं वारणाननमात्रये वन्दं दारुविघ्ननिवारणम् काशि कालितेतसाशिशिष्क्षापारवश्च विनाशक शशिभाषक केशवाजिशमर्जित गौरीशगुप्त महाधनम वरणन आश्रिए वंदारु विघ्न निवारण पेशक पाप से दुर्जन शोषक सुविशेषक पोषक सुजन से सुंदरवेशक निर्दोषक मूषकं तद्विरुह्य भक्तमनीषितप्रतिपादकं वारणाननमाश्रये वन्दारुविघ्ननिवारणं वासवादि सुरक्षितं कृतवासुदेवाभीक्षितं वासवानमुरुप्रभाभिरुपासनपासकाधिकसौहृदं सु हासकं दुरहं कृते निर्यासकं रक्षस्त ते वारणाननमाश्रये वन्दारुविघ्ननिवारणम् बाहुलेयगुरुं त्रयेयं प्राग सर्वगणेश्वरम् गुहितं मुनिमानसैरव्याहताधिकवैभवम् आहिताग्निहितं मनीषिविरूहितं सर्वत्र तं वारणानमात्रये वन्दारुविघ्ननिवारणं केळिजितसुरशाचिनं सुरपालपूजितपादुकं व्यालपरिभृढ ृढसङ्कङ्कणं भक्तालिरक्षणदीक्षितं कालिकातनयं कलानिधिमौलिमं माम्नाय स्तुतं वारणाननमाश्रये वन्दारुविघ्ननिवारणं दक्षिणेन सुरेषु दुर्जनशिक्षणेषु पटीयसा रक्षसामप मोदकेन मोहोक्षवा प्रेयसा लक्षायजपतो येन वै वारणाननमाश्रये वं दारुवेनिवारणं रत्नगद्भगणेशरस्तुतिनोत्नपद्य रचतिं पठेत् यत्नवान्यप्रतिदिनं वाक्पवाक् प्रत्न्यवाक्प्रज्ञवाक्सदृशाब्दकाम्

వారణానమాశ్రయారుణం సిద్ధి నాయక బల సిద్ధాంతిమణ్య సిద్ధయే పఠతాను వాసరమీక్ష మనీషిణ శ్రద్ధయా నిర్విఘ్నసంపద్ధిర్రీసుబ్రహ్మణ్యయోగ విరచితం రత్నగర్భవే స విలాస స్ संपोदम दं, लोका समस्ता सुखिनो भवंतु लोका समस्ता सुखिनो भवंतु लोका समस्ता सुखिनो भवंतु वोम चैन तेच्छान तेच्छान ते हे स्थिति व्यादम दैवज्ञानी अभिनवश्रीविद्वान चेन्नई कन्नै नलभितो मिले